पुरस्येनो नमाधिरमं सुमस्मै शिरो दासस्य नमूचेर्मधायन् रावन्नमेयम् साव्यम् ससन्तम् वृणग्राजासपिशासम् स्वस्ति दिविप्रोरहीमायस्य दृढाः पुरो वज्रेन् श्रवसानदर्दः सुधामन्दद्रेग्नो अप्रमृश्य मृजुश्वरेदात्रम् दासुषेदाः सवेदसम् दशमायम् दशोऽनिन्तोतु जमिन्द्रस्वभिष्टिसुम्नः आदग्रम् सस्वदिभम् ज्योतानाय मातुर्नसीमुपसृजाय यज्ञैः सजीम् श्रुधो वनते अप्रातीतो बिभ्रद्वज्रम् रत्रहणम् गभस्तौ तिष्ठद्धरी अध्यस्ते भगत्ते वचो युजा वहत इन्द्र विश्वम् सनेमते वसानव्या इन्द्रप्रभूरवस्तवन्त येनायज्ञैः सप्तयत्पुरः शर्मसारदीर्दर्धन्दासेः पुरुगुत्साय शिक्षन् त्वम् रथ इन्द्रपूर्व्यो भोर्वरिवस्यन्नुशने काव्याय परानववास्त्वमनुजेयम् महे मित्रे दधाधस्वर्णपादम् त्वम् धुनीरिन्द्रधुनीमदेर्णोरपः स्रवन्तीः प्रयच्छ मुद्रमतीसूरपर्षिपारया दुर्वसंयतुम् स्वस्ति तव हत्यदिन्द्रविश्वमायौ सहस्त्वौ धुनीचुपूदीयाघशिष्वभिर्दीदयदिग्दुभ्यम् सोमेभिः सन्दन्दभीतिरत्नभृतिः पथ्या अर्कैः इमावत्त्वा पुरतमस्य कारोर्हव्यम् वीरहव्याहवन्ते धियो रथेष्टा भजरम् नवीयोरयर्विभूतिरीयते वचस्या तमस्तु न इन्द्रम् यो विदानो गिर्वाहसङ्गेर्भिर्यज्ञवृद्धम् यस्य दिवमतिमह्ना पृथिव्याः पूर्वमायस्य रिरिचैमहित्वम् स चरितमो वयुनन्त दन्वत्सूर्येण वयुनवच्चकार कदा देवर्ता अमृतस्य धावे यक्षन्तो न मीनन्ति स्वधावः यस्ता चकार सगुहस्विन्द्रः कमाजनम् चरति कासु भिक्षु कस्ते यज्ञो मनसे संवरायको अर्कयिन्द्रकथमः सहोता इदाहि देवे वीषतः पुराजा प्रत्नास आसु पूर्वकृत्सखायः ये मध्यमास उत नूतनास उतापमस्य पुरुहूतबोधि तम् पृच्छन्तो बारासः पराणि प्रत्नाद इन्द्रश्रुत्यानुयेमुः अर्चामसि वीरब्रह्मवाहो या देव विद्मता त्वा महान्तम् अभित्वा पाजो रक्षसो विदस्थे महीजज्ञानमभिदत्सु तिष्ठ तव प्रत्रेण युज्येन सख्या वज्रेण दृष्टो अपदानूदस्व सदस्रोधेन्द्रनूतनस्य ब्रह्मण्यतो वीरकारुधायः त्वम् या आविप्यदिवीद्रीणाम् सस्वद्बभूथ सुखभजेष्टौ प्रोदये वरुणम् मित्रमिन्द्रम् मरुतः कृष्णावासेनो अद्य प्रभूषणम् विष्णोमग्निम् पुरम् धिंसवितारमोषधीः पर्वतांश्च इमवुत्वा पुरुषागप्रयज्यो जरितारो अभ्यर्थ्यन्त्यर्कैः श्रुधीहवमाहूभतो भूवानो नत्वा वाङ्न्यो आवृतत्वदस्ति नो महावाचमुपयाहि विद्वान् विश्वेभिः सूनो सहसो यजत्रैः ये अग्निजिह्वारे दशाप आसुर्ये मनुम् चक्रुरुपरन्दसाय स नो बोधिपुरजेता सुकेषु तदुर्गेषु पथिकृद्विदानः ये अश्रमासपुरभो बहिष्ठास्तेभिर्न इन्द्राभिवक्षिवागम् ये कयिद्धव्यश्चर्षणीनामिन्द्रम् रङ्गेर्भिरभ्यर्च आभिः
यः पत्यते वृषभो वृष्यावान् सद्यः सत्त्वा गुरुमायः सहस्वान् तमो नः पूर्वे पितरो नवग्वाः सप्त विप्रासो अभिवादयन्तः नक्षत्राभम् ततूरिम् पर्वदेष्ठामद्रोघवाचम् मतिभिः सविष्टम् तमीमह इन्द्रमस्य राजः पूर्ववीरस्य नृपतः पुरुक्षोः यो अस्क्रीधो रजरः स्वर्भान्तमाभरहरिवो मादयध्यै तन्नो विवाचो यदि ते पुराजिज्जरितार आनतः सुम्नमिन्द्र तस्ते भागः किम् वयो दुद्रखेद्वः पुरोहोदपुरुवदोऽसुरघ्नः तम् पृच्छन्ति वज्रहस्तम् रथेष्टामिन्द्रम् वेपीवक्वरीयस्य लोगीः द्विग्राभम् तु विकूर्म्यम् प्रभोदाम् गातुमीषेण क्षतेतुम् रमच्छ अजाहत्यम् मायया वावृधानम् मनोजुवास्तफलः पर्वतेन अच्युताचिद्वीरिता स्वो रुजो विदृढादृषदा वीरप्सिन् तम्बोधियानव्यस्यासविष्ठम् रत्नम् रत्नवत्पारिदम् सयध्यै स नो वक्षदलिमानः सुबम्भेन्द्रो विश्वान्यति दुर्गाणि आजनाय दुर्गाणि पार्थिवानि दिव्यानि दीपयोऽन्तरिक्षा तपावृणन् विश्वतः सोऽधिषातान् ब्रह्मद्विषे सोदयक्षामपश्च भुवोजनस्य दिव्यस्य राजा पार्थिवस्य जगदस्त्वेन्द्रके धिष्ठवज्रम् दक्षिणयेन्द्रहस्तविश्वाजुर्यजगसेऽपि मायाः आसंयतमिन्द्रणः स्वस्तिम् सत्रतूर्याय बृहतीमवृद्धाम् यजादाधान्यार्याणि वृत्राकरो वज्रम् सुदुगानाभूषाणि स नो नियुद्भिः पुरुहूतवेधो विश्ववाराभिरागहि प्रयज्यो न या अदेवो वरतेन देवाभिर्यायितु यमामध्यद्रिक् सुरयित्वम् निमिश्रयन्द्रतो मे स्तोमे ब्रह्मणि सस्यमानमुक्ते यद्वा युक्ताभ्याम् मघमङ्गलेभ्याम् बिभ्रद्वज्रम् बाह्वोरिन्द्रयासि यद्वा दिविपार्ये सुष्मीमिन्द्रवृत्रहत्येव शिशूरसातौ यद्वा रक्षस्य बिभ्युषो अविभ्यतरन्धयः श्रद्धत इन्द्रदस्यून् पादासुतमिन्द्रो अस्तु सोमम् रणेनीरुग्रो जरितारभूति कर्ता वीराय सुष्वाय पुलोकम् दातावतुस्तु पते कीरयेचित् गन्ते यान्ति समराहरिभ्याम् बभ्रिर्वज्रम् पपिः सोमम् ददीर्घाः कर्ता वीरम् नर्यम् सर्ववीरम् श्रोताहवम् कृणतस्तोमवाहाः अस्मै वयम् यद्भावनतद्विवेक्ष्मयन्द्राययो नः प्रदिवो अपस्कः सुते सोमेस्तुमसि संसदुक्थेन्द्राय ब्रह्मवर्धनम् यथा सत् ब्रह्माणि च गृहे वर्धनानि तावत्त इन्द्रमतिभिर्विविष्मः सुते सोमे सुतपाः सन्तमानिरान्द्याक्रिया स्वमक्षणानि यज्ञैः स नो बोधिपुरोला सम्भ्रानः पिबातु सोमङ्गोरुजीकमिन्द्र येदम् बर्हिर्यजमानस्य सीदोरम् गृहीत्वा यतवु लोकम् समन्दस्वाह्यनिजोषमुग्रप्रत्वा जिज्ञासा जिमे अश्रुवन्तु प्रेमे हवादः पुरुहूतमस्मे आत्वेयम् धीरवस इन्द्रयम्याः संवत्सकायः संयथा सुतेषु सोमेभिरीम् प्रणता भोजमिन्द्रम् कुपित्तस्मा असदिनो भराजनदृष्टिमिन्द्रो वसे मृधाति ये वेदिन्द्रस्तुते अस्ताभि सोमे भरद्वाजे रक्षयतिन्मघोनाः असद्यथा जनित्र उदसूरीरिन्द्रो राजो विश्ववारस्य दाता
ऋषामत इन्द्रे श्लोकमुक्था सजा सोमेषु सुतपारिजीषी अर्चत्र्यो मघवानृभ्यमुक्थैर्यक्षो राजा गिरामक्षीदोतिः ततो निर्वीरो नर्यो विचेता श्रोताहमम् गणतपुर्योतिः वशस्संतो नराम् कारुधाया वाजीस्तुतो विदधेदातिवाजम् अक्षो न चक्र्यो सूरबृहन्प्रते मह्नारीरिचेरोदस्यो वृक्षस्य नुते पुरुहूतभयाभ्यूतयोरुरुहरिन्द्रपूर्वीः सचीवतस्ते पुरुषाकसाकागमाविव श्रुतयः सञ्चरणीः मत्सानाम् न लन्तयस्त इन्द्रदामन्वन्तो अदामानः सुदामन् अन्यदर्वरमन्यदुष्कोसश्च सन्मुहूराचक्रीन्द्राः मित्रो नो अत्र वरुणश्च पूषार्योपसश्च पर्येतास्ति यत्तदापो न पर्वतस्य वृक्षा दुःखेभिरिन्द्रालयन्त यज्ञैः तन्त्वाभिस्तुष्टतिभिर्वाजयन्त आजन्न जग्मुर्गिर्वाहो अश्वाः गजञ्जरन्ति शरदो नमासा नद्या भयिन्द्रामवकर्षयन्ति वृद्धस्य चिद्वर्धतामस्य तनोस्तोमेभिरुक्थैश्च दस्यमाना न भीलवे न मतेन स्थिराय न शर्धते दस्युजूदायस्तवान् अज्रागिन्द्रश्च गिरयश्च गृष्वागम्भीरे चिद्भवति गाधमस्मै गम्भीरेण उरुणामत्रिन्द्रेषोजन्धि सुतपावन्वाजान् स्थावूषु ऊर्ध्वभूति अरीषण्यन्नक्तोर्व्योष्टौ परिजज्ञायाम् स च स्वनायमवसे अभीकयितो वातमिन्द्रपाहि ऋषः अमाचैनमरण्ये पाहि ऋषो मदेव सतहीमाः सुवीराः जातभूतिरममाजापरमाजामध्यवेन्द्रसुष्मिन्नस्ति ताभिरोषु वृत्रहत्ये वीर्न एभिर्तवाजैर्महान्न उग्र आभिस्पृथो विशतीररीषण्यन्न मित्रस्य व्यथया मन्यमिन्द्र आभिर्विश्वा अभिरुजो विषूचीरार्याय विशोपदारीर्दासीः इन्द्रजामय उत जेजामयोर्वाचीनासो मनुषो युज्रे त्वमेणाम् मिथुरासवांसि जहि वृष्ण्यानि कृणिहि पराचः शूरो वासूरम् वनते शरीरैस्तनूरुजातरुषि यकृण्वैते तोके भागोषतन ये जत्सु विक्रन्दसि उर्वरा सुब्रवैते न हि त्वा शूरो न दुरो न धृष्टर्नत्वा योधो मन्यमानो युयोध इन्द्रनकेष्वा प्रत्यस्तेषाम् विश्वा जातान्यभ्यसितानि समत्यत उभयोर्ब्रह्ममयोर्यदि वेधसः समिधे हवन्ते नृत्रे वा महो नृपतिक्षये वाव्यचस्वन्ता यदि विदन्तसैते अधस्मानो चर्षणजो यदे जालिन्द्रत्रातोदभवावरूता अस्माकासो ये ऋतमासो अर्य इन्द्रसूरयो दधिरे पुरोनाः अनुदे दायि मह इन्द्रियाय सत्रा देवि स्वमनोवृत्रहत्ये अनुक्षत्रमनुसो यजत्रेन्द्र देवेभिरनुते नृषक्ये ये मानस्पृथः समाजा समत्स्विन्द्ररारन्धिमीधतीरदेवीः विद्यामवस्तोरवसा गृणन्तो भरद्वाजा उदत इन्द्रनूनम् स्मृधीन इन्द्रह्वयामसित्वा महोवाजस्य सातौ वा वृषाणाः संयद्विसोऽयम् दसूरसाता उग्रन्नो वःपाध्ये अहन्दाः त्वाम् वाजीहवते वाजिनेयो महोवाजस्य गध्यस्य सातौ त्वाम् वृत्रेष्विन् दधत्वजिम् तरुत्रम् त्वाम् चष्टे मुष्टिहा गोषु युध्यन्
त्वम् कविम् चोदयोर्कसादौ त्वम् चतुष्टम् दासुषे वक् तम् शिरो अमर्मणः पराहनदिग्वायसंस्यम् करिष्यन् तम् रथम् प्रभारो योधमृष्टमाभो युध्यन्तम् वृषभम् दसद्युम् त्वम् दुग्रम् वेदस वेदचाहन् त्वम् तुजिम् गृणन्तमिन्द्रदूतोः त्वम् तदुक्थमिन्द्रबर्हणागप्रयच्छता सहस्रासूरदर्शि अवगिरेर्दासम् संवारम् हन्त्राभोदिवो दासम् चित्राभिरूति तम् श्रद्धाभिर्मन्दसारः सोमैस्तभीत ये च भूरिमिन्द्रशिष्वप् त्वम् रजिम् पिठीनसेदसस्यम् शक्यम् सहस्रासच्चासकाहन् अहम् चलदत्सूरिभिरानस्याम् तवद्याय इन्द्रसुम्नमोजाः त्वया यत्स्तवन्ते सधवीरवीरास्त्रिवरूथेन नहूराजविष्ट भयन्ते अस्यामिन्द्रद्युम्नहूतौ यस्याममहिनः प्रेष्ठाः प्रातर्धनिः क्षत्रश्रीरस्तु श्रेष्ठो घने वृत्राणाम् सनयेधनानाम् किमस्य मदे किमस्य पीताविन्द्रः किमस्य सख्ये चकार रणावाये निषदिकिन्ते अस्य पुराविविद्रे किमुनूदनासः सदस्य मदे सद्वस्य पीताविन्द्रः सदस्य सख्ये चकार रणावाये निषदिकिन्ते अस्य पुराविविद्रे सदुनूतनासः न यजते महिमनस्तवस्य न माघवन्मघवत्वस्य विद्मा न राधसो राधसो नूतनस्येन्द्र न किर्ददृश इन्द्रियन्ते एतत्यन्त इन्द्रियमाचेदियेनावधीर्वरसीखस्य शेषाः वज्रस्य यत्ते नियतस्य दुष्माः स्वनात्तीदिन्द्रपरमो ददार वधीरिन्द्रो वरसीखस्य शेषोऽभ्यावर्तिने जायमानाय शिक्षन् जीवतो यद्धरीयुपीयायाम् हन्पूर्वे अर्धेभियसा परोदत् संसच्छदम् वर्मिण इन्द्रसाकम् यव्यावत्याम् पुरुहूतस्रभस्या ऋचीवन्तस्रवे पत्यमानाः पात्राभिन्दानान्यर्थान्यायन् यस्य गावा वरुडासूयवस्यू अन्तरूषु चरतो रेरिहाणा ससृञ्जायाय दुर्वसम्परादाद्विजीवतो दैवपादाय शिक्षन् द्वयाग्नेरथिनो विंशतिङ्गावधूमतो मघवामह्यम् सम्राट् अभ्यावर्ती चायमानो ददादिशूनाशेयम् दक्षिणापार्थवानाम् आगावो आत्मन्नतभद्रमक्रंसीयम् दुर्गोष्ठे रणयन्तस्मै प्रजापतेः पुरुरूपायिहस्विनिराय पूर्वीरिषसो दुहानाः इन्द्रो यज्वने वृणते च शिक्षत्युपेददादिनः स्वम् मूषायति भूयो भूयो रजमिदस्य वर्धयन्न भिन्ने खिल्ले विदधाजे भयम् नदानासम् दिनत भातितस्कारो नासा मामित्रो व्यथिरादधर्षति देवांश्चयाभिर्यजते ददादिजोगित्ताभिस्सजते गोपतिः सह नदा अर्वा रेणुककाटो अश्नुतेन संस्कृतत्रमुभयन्ति ता अभि मृगायमभयम् तस्य ता अनुगावो मत्तस्य विचरन्ति यज्वनः गावो भगो गाव इन्द्रो मे अच्छान् गावः सोमस्य प्रथमस्य भक्षः इमाया गावस्य नादेन्द्र इच्छामि धृता मनसा चिदिन्द्रम् यूयम् गावो मेद यथा कृतञ्चिदश्रीरम् चित्कृथा सुप्रतीकम् भाद्रम् गृहम् भद्रवाचो बृहद्गोवय उच्यते सभासु प्रजावादी सूर्यवासम् विशन्ति शुद्धा अपस्तु प्रभाणे विशन्ति
मावस्तेन येषतमागतम् सः परिवोहेति रुद्रस्य वृद्ध्याः उपेतमुपपर्चन वासुकोषोपवृच्छला उपार्णभस्वरेन्द्रवीर्ये भद्रम् नो अपि वादयमनाः हरिः ॐ इन्द्रम् मोनः सख्याय देवर्महो यन्तः सुमतये चकानाः महो हि दाता वज्रहस्तो अस्ति महामूरण्णमवसेयजध्वम् आयस्मिन् हस्ते रर्या विभिक्षुरारथे हिरण्यये रथेष्टाः आरस्मयोगभस्योस्तूरयोराध्वन्नस्वासो वृषणो युजानाः श्रियेते पादादुभावे वक्षर्धृष्णर्वज्रीतवसा दक्षिणावान् वसानोत्कणम् सुरभिन्द्रसेकणम् स्वा अन्ननेदविषिरो बभूथ सतो महाविश्वरमसुतो भोद्यस्मिन् भक्तिः पच्यते सन्धिधानाः इन्द्रनस्तुवन्तो ब्रह्मकारा उक्था संसन्तो देववादतमाः ते अन्तः सवसोधा यस्य विदुपावधे रोदसी महित्वा आतासूरिः प्रेणति तूतु जानो यूथे वाप्सु समीजमानभूति एवेदिन्द्रः सुभवरिष्वो अस्तूति अनूतिः सत्त्वा एवाहि जातो असमात्योजाः पुरु च वृत्राः नदिनिदस्यून् भूजयित्वा वृधे वीरायम् एको अजुर्योजायते वसूनि प्ररीरिते दिव इन्द्रः पृथिव्या अर्धमिदस्य प्रतिरोदसी उभे अधा मन्ये बृहद सूर्यमस्य यानि साधारणकिरामीनाति दिवे दिवे सूर्यो दर्शतो भोद्विसत्त्वान्यर्भिया शुक्रतुर्धात् अद्याचिन्नचितपो नदीनाम् यदाभ्योरदो गातुमिन्द्र निपर्वता अध्वसतो नसे दस्त्वया दृढानि शुक्रतो रजांसि सत्यमित्रन्नत्वा वाङ्गण्यो अस्तीन्द्रदेवो नमत्योज्यायान् अरण्यम् परिचया नमन्नो वा सृजो अपो अच्छा समुद्रम् त्वमपो विदुरो विषोचीरिन्द्रदृढमारुजः पर्वतस्य राजा भवो जगदश्चर्षणीनाम् साकम् सूर्यम् जनयन्त्यामुषासम् अभूरेको रजिपते रजीनामागस्तयो रथिथा इन्द्रकृष्टीः वितोके अच्युतनाये च सूरे वोचन्तचर्षणयो विवाचः तद्भिजेन्द्रपार्थिवानि विश्वाच्युतानि चिचावयन्ते रजांसि या वाक्षामा पर्वता सोपनानि विश्वम् दृढम् भजते अध्वन्नाते तम् कुत्सेनाभितुष्टमिन्द्रासुषम् युध्यकुजभङ्गविष्ठौ तस प्रभित्ते अथ सूर्यस्य मुषायश्चक्रमविवेरपांसि तम् सदान्यपदम्भरस्य पुरो जगन्था प्रतिनिदस्योः अशिक्षो यत्प्रसच्छा सतीवो दिवो दादाय सम्भते सूतक्रे भरद्वाजाय गृणते वसूनि ससत्यसत्त्वन्महतेरणाय रथमातिष्ठतुमिर्नभीवम् यायि प्रापथिन्नवसोपमद्रिक्पृचश्रुतस्रावय चर्षणिभ्यः अपूर्व्यापुरुतमान्यस्मै महे वीराय तपसे तुराय विरप्सिने वज्रुणे सन्तमानि वचाम् स्यासास्थवीराय दक्षम् समातरा सूर्येनाकवीनामवासयद्रुजदद्रिम् गृणानः स्वाधीभिर्रिक्पभिर्वामसानमुदुस्वियानामस्मितन्निदानम् सवन्नीभिर्रिक्पभिर्गोषसस्वन् विदज्ञोभिः पुरकृत्वा जिगाय पुनः पुरोहा सखीभिः सखीयम् दृढारो रोजकविभिः कविः सन्
सनीव्याभिर्जरितारमच्छामहोवाजेभिर्महद्भिश्चतुष्टैः पुरुवीराभिर्वृषभक्षितीनामागिर्वनस्सु विदाय प्रजाहि सदर्गेण सवसा तक्तो अत्तैरप इन्द्रो दक्षिणतस्तु राणान् इत्थादृजानानपावृदर्थम् दिवे दिवे विविषुरप्रमृश्यम् यगोजिष्ठ इन्द्रतम् सुनो दावदो वृषन् स्वभिष्टिर्दास्वान् सोमस्यम् यो भनभस्व स्वो वृत्रा समत्सु सासह दमित्रान् त्वाम् हि इन्द्रवसे विवाचो हवन्ते दर्शनयः सूरसातौ त्वम् विप्रेभिर्विपणीन्द्रदायस्तो दलित्सनितावाजमन्वा त्वन्ताम् इन्द्रोभयाङ्गमित्रान् दासा वृत्राण्यार्या च सूर अधीर्मने वसुधीदेभिरकैलाविरचुदर्शनान् प्रेतमा सत्त्वन्न इन्द्रागवाभिरोदीर्घा विश्वायोरभिता वृधे भूः स्वर्गातायध्वयामदित्वा युध्यम् तो नेमधीता वृत्सुसूरा नूनम् न इन्द्राभराजस्याभवा वृणीक उतनो अभिष्टौ इच्छागणन्तो बहिरस्य सर्वम् दिविष्यामपार्ये गोषतमाः सञ्चत्वे जग्मुर्गिर इन्द्रपूर्वेर्विहद्वद्यम् दिविभो मनीषाः पुरा नूनम् च स्तुतयर्षीणाम् पस्पृथ इन्द्रे अध्युत्थार्का पुरुभूतो यः पूर्वभूतदर्भाम् एकः पुरप्रशस्तो अस्ति यज्ञैः तथो न महेशवसेयुजानो ओस्माभिरिन्द्रो भूत् नयम् हिमसमम् यधीतयो न वाणीरेन्द्रम् नक्षन्तीदभिवर्धयन्तीः यदि स्तोतारः शतम् यत्सहस्रम् गणन्ति गर्वाणसंसम् तदस्मै अस्मायेतद्दिव्या अर्चेव मासामि वीक्षयिन्द्रेऽन्ययापि सोमाः जनम् न धन्वन्नभिदम् यदावः सत्रा वा वृषर्भवनानि यज्ञैः अस्मायेतन्मह्याम् घोषमस्मादिन्द्राय स्तोत्रम् मतिभिरवाचि असद्यथा महतिवृत्रतो जयेन्द्रो विश्वायोरभिता वृधश्च कदा भुवन्नतक्षयाणि ब्रह्म कदा स्तोत्रे सहस्रपोष्यम् दाः कदा स्तोमम् राजोऽस्य राजा कदा धियः करशिवाजरत्नाः करिः स्वित्तदिन्द्रयन्द्रघन्द्रेन् वीरैर्वीरान्नीलया सेजयानीन् ऋधादुगाधीजया दिवोष्वेन्द्रद्युम्नम् स्वर्वध्येह्यस्मे करिः स्वित्तदिन्द्रयज्जरित्रे विश्वत्सुब्रह्म गणवः सविष्ठा कदा धियो नियुतो युवासे कदा गोमघाहवनानि गच्छाः स गोमघाजरित्रे अश्वश्चन्द्रावाजस्रवसो अधीदेहि वृक्षाः पीपिहेषस्तु दुघामिन्द्रधेनुम् भरद्वाजेषु सुरुचोरुरुच्याः तमानूनम् वृजनमन्यथा जिच्छूरो यच्छक्रविदुरो गृणीषे मानिररम् शुक्रदुघस्य धेनोराङ्गिरसान् ब्रह्मणा विप्रजिन्व सत्रामदा दस्तव विश्वजनन्याः सत्रारायोधे पार्थिवासः सत्रावाजा नाम भवो विभक्ता यद्देवेषु धारयथा सूर्यम् अनुप्रये नमोजो अस्य सत्रादधिरे अनुवीर्याय शिवमगृभेदुधेर्वते चक्रतुम् रञ्जन्त्यपि वृत्रहत्ये तम् सध्रीतिरुदयो वृष्ण्यानि पुंस्यानि नियुतस्तुरिन्द्रम् समुद्रम् न सिन्धवमुक्तदुष्मावरुव्यज सङ्गिराभि सन्ति स राजस्थामुपसृजा गृहाणः पूरुश्चन्द्रस्य त्वमिन्द्रवस्वाः
पतिर्बभूथा समो जनाः नामेको विश्वस्य भुवनस्य राजा स तु श्रोधिस्वत्यायो भोजर्जौर्नभूमाभिरायो अर्यः असो यथा नः सवासा च कानो युगे युगे भयसा चैकीकानः अर्वाग्रहम् विश्ववारन्तमुग्रेन्द्रयुक्तासो हरयो वहन्तु कीरिश्चिद्धित्वाः ते सर्वान् जीवनीवतमादस्ते अद्य रोद्रोणेहरजः कर्मात्मन्पुराणासरिज्यन्तो अभूवन् इन्द्रो नो अस्य पूर्व्यः परीयाद्युक्षोमदस्य सोम्यस्य राजा आसस्राणासस्तवसानमच्छेन्द्रम् सुजापे रक्षासो अश्वाः अभिस्रवरिज्यन्तो वहे जन्नो जिन्नुवायोरमृतम् विदस्येत् अरिष्ठास्य दक्षिणामियर्तीन्द्रो मघोनाम् तु विगोर्विदमः यया वज्रिमः पर्यास्यम्भो मघाचरक्षोदयसे विसूरीन् इन्द्रो वाजस्य स्थवीरस्य दातेन्द्रो गीर्भिर्वर्धताम् वृद्धमाः इन्द्रो वृत्रम् वनिष्ठोऽस्तु तत्पाता सूरिः प्रेणति तूतु जानः अपादितवुदूरश्चित्रतमो महीम् वर्षद्युपतीमिन्द्राहूतिम् अन्यसीम् धीतिम् दैव्यस्य यामञ्जनस्य राजिम् वानते सुदानोः दूराच्चिदावसतो अस्य कर्णाघोषादिन्द्रस्य रञ्जतिब्रुवाणः येयमेनम् देवभूतिर्वृत्याम् मद्या अगिन्द्रविजयगच्छमाना तम्बोधियापरमया पुराजामजरविन्द्रमभ्याघोषकैः ब्रह्मादिगयोदधिरे तमस्मिन् महांशस्तोभो अधिवर्धनिन्द्रे वर्धाद्यम् यज्ञमुतसोपैन्द्रम् वर्धाद् ब्रह्मगिरमुक्था जमन्न वर्धाहीनवृतसोजामन्नक्तोर्वर्धान्मासाः शरदोद्यावैन्द्रम् येवादिज्ञानम् सहसे असामिवावृधानम् राधसे च श्रुताय महामुग्रमवासे विप्रनूनमाविवासे मवृत्रतूर्येषु मन्त्रस्य कवेर्दिव्यस्य वह्नेर्विप्रमन्मनोवचनस्य मध्वाः अपाडस्तस्य जलस्य देवेणो युवस्य गणते गो अग्राः अयमोधानः पर्यद्री मुस्रार्गजेदिभिर्विदयुज्योजानः रुजतरुग्नाम्बिफलस्य दानम् पणीर्वजोभिरभ्योदजिन्द्राः अयम् ज्योदयदद्युतोऽब्जाक्तोन्दोरावस्तोः शरदैन्दोरिन्द्र इमम् केतुमादधर्णोचिगह्नाम् सुतीजन्मनभुषदश्चकार अयम् रोजयदरुचोरुचानो ओयम् वासयद्वेदेन पूर्वीः अयमीयदरितयुग्भिरस्वैः स्वर्विदानाभीनादर्शविप्राः नोग्रे रते प्रत्रलाजन्निषः पिन्ववसुदेयाय पूर्वीः अपवोषधीरसुनादानिकार्वतोर्नृतसेरिः इन्द्रपिबदुभ्यम् सुतोमदायावस्य हरीमुचासखाय उदप्रगाय गण आनिषद्याथा यज्ञाय गणते भयोधाः अस्यापि भयस्य यज्ञान इन्द्रपदाय क्रत्वे अवीवो विरप्सिन् समूते गावो नरावो अद्रिन्द्रम् समह्यन् पीतजे समस्मै समिद्धे अग्नौ सुतयन्द्रसो महात्वा वहन्तु कराजो वरिष्ठाः स्वायतामनासाजो हबीबीन्द्राजाहि सुभिताय महेनाः आयाहितस्वतु सताय याधेन्द्र महामनसा सोमपेयम् उपब्रह्माणि शृणव इमानोधाते यज्ञस्तन्वे एवयोधात् इन्द्रदिविवार्येयधृजद्वास्वे सदरजेयत्रवासि
अतो नो यज्ञमवासे नियुत्वान् सजोषाः पाहि गिर्वनो मरुद्भिः अहेलमानमुपायाहि यज्ञम् तुभ्यम् भवन्त इन्द्रवस्तुदासाः गावो न वज्रेन् समो गो अच्छेन्द्रागाहि प्रथमो यज्ञियानाम् याते कारुत्सुकृताया वरिष्ठाय यासस्वत्पिबसि मध्वपूर्णिम् तया पाहि प्रते अध्वर्युरस्तात् ते वज्रो वर्धतामिन्द्रगव्योः येषद्रप्सो वृषभो विश्वरूपैन्द्राय वृष्णे समगारि सोमाः एतम् दीवहरिवस्थादनुग्रहस्ते जीवे प्रतिभियस्ते अन्नम् सुतः सोमो असूदादिन्द्रवस्यानयम् देयांसि गिरिवेदनाय एदन्ति निर्बहुपायाहि यज्ञम् तेन विश्वास्तवीषीरावृणस्व वयामसिर्तेन्द्रयाह्यर्वाननम् ते सोमस्तन्वे भवाति शतक्रतो वादयस्मासु तेषु प्रास्मावृतनासु प्रभिक्षो प्रत्यस्मै विपीषते विश्वानि विदुषे भर अरङ्गमाय जग्भजे पश्चाद्दध्वनेन रे ये मेनम् प्रत्येतानस्व मेभिः सोमपायमम् अमत्रेभिर्विजीषिणमिन्द्रम् सुतेभिरिन्दुभिः यदि सुतेभिरिन्दुभिः सोमेभिः प्रतिभूषत वेदा विश्वस्य मेधीरो दृढत्तन्तमिरेषते अस्मायुगन्धसोद्धर्यो प्रभरासुतम् कुपित्समस्य जेन्यस्य सर्धातोऽभिसुस्तेन वस्तुरत् यस्यत्यच्छम्बरम् वदे दिवो दासाय रन्धयाः अयम् स सोमा इन्द्रते सुतः पिब यस्य तीव्रसुतम् वदम् मध्यमन्तम् च रक्षसे अयम् स सोमा इन्द्रते सुतः पिब यस्य गा अन्तरस्मानो मदे दृढा अवादृजः अयम् स सोमा इन्द्रते सुतः पिब यस्य मन्दानो अन्धसो माघो नन्दऋषे सवाः अयम् स सोम इन्द्रते सुतः पिब यो राजिवोरिन्दमो योद्युम्नैर्द्युम्नवत्तमः सोमः सुतस्त इन्द्रतेऽस्तिस्वधापते मदाः यः षड्वस्तु विषग्पदे राजो धामादीनाम् सोमः सुतस्त इन्द्रतेऽस्तिस्वधापते मदाः येन वृद्धो न शमासादुरो न स्वाभिरोतिभिः सोमः सुतस्य इन्द्रतेऽस्तिस्वधापते मदाः यमूवो अप्राहनम् गृणीषे सवसस्पतिम् इन्द्रम् विश्वासाहम् नरम् मङ्गिष्टम् विश्वदर्शनिम् यम् वर्धयन्तीर्गिरः पतिम् तुलस्य राधसः तमिन्वस्य रोदसी देवी सुष्मम् सपर्यतः तद्वामुक्तस्य बर्हणेन्द्रायो वस्त्रणीषणि विपोनयस्योदयोऽपि यद्रोहन्ति सक्षिताः अपि तद्दक्षम् मित्रो निवीयान्पमानो देवेभ्यो वस्यो अचैत् सतवांस्थौलाभिर्धौतरीभिर्विष्यापाजिरभवत्सखिभ्यः तस्य प्रतिभेदाः पायिस्विजेमनांसि देवासो अक्रन् तथा नो नाम महोवचोभिर्वपुर्दृशयेभ्येन्यो व्यावः युमत्तमम् दक्षम् देह्यस्मे देभाजनानाम् पूर्वीररातीः वर्षीयो वयः कृणयसचेभिर्धनस्य सातामस्माविद्धि इन्द्रदुभ्यमिन्नाघवन्न भूम वयम् धात्रे हरिभोमा विवेनः न कीराभिर्दृशे मध्यत्रा किमङ्करध्वजोदनम् त्वाहुः माजस्य नेवृषभनोररीधा माते रेवतः सख्येरीषाम पूर्वीष्ट इन्द्रनिश्चिधोजनेरुजह्यसश्वे प्रबृहाप्रेणतः उदभ्राणीतस्तनयन्नियत्तेन्द्रो राधांस्यस्यानिगव्याः त्वमादिप्रतिवः कारुधायामात्वा दामान आदाभन्मघोनाः
अध्वर्यो वीरप्रमहे सुतानामिन्द्राय भरसह्यस्य राजा यः पूर्व्याभिरुतनूतनाभिर्गेर्भिर्वा वृधे गृह्णदा वृषीणाम् अस्य मदे पुरुवर्पांसि विद्वानिन्द्रो वृत्राण्यप्रतीजघार तमप्रहोषि मधुमन्तमस्मै सोमम् वीराय शिप्रिणे पिबध्यै पादासुतमिन्द्रो अस्तु सोमम् हन्ता वृत्रम् वज्रेण मन्दसानः गन्ता यज्ञम् परावतश्चिदच्छावसुद्धीनामाविताकारुधायाः इदम् जगत्पात्रमिन्द्रपाठमिन्दस्य प्रियममृतमपायि मत्स्यत्यथासौ मनसाय देवम् या अस्मद्वेषो युजवद्यम् गाः येनामन्दानो जगिसूरशत्रूञ्चामिमजामिमुखभन्नमित्रान् अभिषेणाम् अध्या आदेदीसानाम् पराजयिन्द्रप्रवृणा जगी च आदष्ट्वा नो मघवन्निन्द्रवृत्स्वा अस्मभ्यम् महिवरीवः सुगङ्गाः अपाम् तोकस्य तनयस्य जेष इन्द्रसूरीन् क्रीडहिष्मानो अर्धम् आत्वाहरायो वृषाणो युजाना वृषारथासो वृषारस्मजोत्याः अस्मत्राञ्चो वृषाणो वज्रवाहो विष्णे मदाय सुयुजो वहन्तु आदे वृषन् वृषाणो द्रोणमस्तर्घृतपृषोर्मजो मदन्तः इन्द्रप्रदभ्यम् वृषाभिः सुतानाम् वृष्णे भरन्ति वृषभाय सोमम् वृषासि दिवो वृषभः पृथिव्या वृषा सिन्धूनाम् वृषभस्तियानाम् वृष्णे दयन्तर्वृषभपीवाय स्वादूरसो मधुपेजोपराय अयम् देवः सहसा जायमान इन्द्रेण युजा परिमस्तभायते अयम् स्वस्य पितुरायुधानीन्दूरमुष्णादसीवस्य मायाः अयमागृणो दुषसः सुपत्नीरयम् सूर्ये अदधा ज्योतिरन्तः अयम् त्रिधातु दिविरोचनेषु त्रिदेषु विन्ददमृतम् निगूढम् अयम् द्यावा पृथिवी विष्टभाजदयम् रथमयनः सप्तरश्मिम् अयम् गोषसच्चापक्वमन्तः सोमो दाधारदसा इन्द्रमुत्सम् श्रोत्रम् च परश्च वाक्यः प्राणापानौ देह इदम् शरीरम् द्वौ प्रत्यम् चावनुलोमो विसर्गा वेदम् तम् मन्येत स यन्त्रमुत्सम् नखश्च पृष्ठश्च करौ च बाहूजङ्घे चोरू उदरम् शिरश्च रोमाणि मांसम् रुधिरस्थिरज्जमेदच्छरीरम् जलभुद्बुदोपमम् भ्रुवौ ललाटे च तथा च कर्णौ हनौ कपोलौ च मुखस्तथा च ओष्ठौ च दन्ताश्च तथैव जिह्वामेतच्छरीरम् मुखरत्नकोशम्